सर्वेभ्यो नमो नमः। भारतस्य संविधानम् उद्देशिका। वयं भारतस्य जनाः भारतं सम्पूर्णप्रभुत्वसम्पन्नं समाजवादिनं सम्प्रदायनिरपेक्षं लोकतन्त्रात्मकं गणराज्यं विधातुम् अस्य संस्था नागरिकाश्च सामाजिकम् आर्थिकं राजनीतिकं च न्यायं विचारस्य अभिव्यक्ते आस्थाय धर्मस्य उपासनायाश्च स्वतन्त्रता प्रतिष्ठाया अवसरस्य च समतां प्रापयितुं तेषु सर्वेषु च व्यक्तिगौरवस्य राष्ट्रस्य एकताया अभिन्नतायाश्च निश्चयिका बन्धुतां वर्धयितुं कृतदृढसङ्कल्पः अस्य अस्मदीयाया संविधानसभाया मध्ये द्वितीये नवचत्वारिंशदधिकं नवदशशतं तमे वर्षे नवम्बर् मासस्य षड्विंशतितमे दिनाङ्के षडधिकं द्विसहस्रतमे विक्रम संवत्सरे मार्गशीर्षे पक्षे सप्तम्यां तिथौ एतेनिदं संविधानम् अङ्गीकृतम् अधिनियमितम् आत्मार्पितं च कुर्मः। धन्यवादः।